मंत्रः चंद्रांशोर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतस्येतुः सत्यधर्म पराक्रमः भूतभव्यगवर्णारः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामपरप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डिनौ शौरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्मयीन्दरः अच्युतप्रथितप्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्ता प्रतिष्ठितः स्कन्दस्कन्दधरो रुयो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यजनेश्वरः अनुकूलशतावर्तः पद्मे पद्मनिरीक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृत् महद्विबुद्धो रुद्रात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो यशोदामोदरः सः महेधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्वे परमस्पष्टः दुष्टापुष्टसुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणः प्राणद प्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनकारः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुः प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाजनः अनिर्विण्णसविष्टो भूर्धर्मरूपो महामहः नक्षत्रनेमि नक्षत्रे क्षमक्षमा समीहनः यज्ञयुज्यो महेशश्च क्रतुसत्रं सतां गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृता सुमुखा सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो दृढक्रोधो वीरबाहुर्